सप्त सवन सृजा वरदा पदलंचन सर्वतेजमय देव शाश्वत आदित्य भास्कर चंद्र चंद्ररश्मी दिवाकर ग्रहणाम दिवस सूर्य मार्तंड सर्वतोष भक्तार सर्वलोकाना प्रभावंत दिवाकर सुरसुत दिवनाथ तम संगात सुखी प्रभाकर कश्यप सप्तसोरथ वाहन हंसार सर्वसत्वना छायोदय दुर्निरीक्षं दुरादर्शं दुःखदारिद्र्यनाशन ग्रहणामग्रगृणनामिहिर प्रणमाम्यहम्। आदित्यं को नमस्कार जे करन्ति दिने दिने जन्मान्तर सहस्रेषु दारिद्र्यमपजा। आदित्यं प्रथम नामं द्वितीयं च दिवाकर तृतीय भास्कर प्रोक्त चतुर्थ च प्रभाकर पञ्चमं च शशाङ्क षष्ठ पुलोकलोचन सप्तम हरिदस्य च अष्टमं च विभावसु नवम दिनकर प्रोक्त दशम द्वादशात्मिक एकादश त्रयमूर्ति द्वादश सूर्यमुच्यते।